अनेन तपसा त्वाम् हीराजर्षिरिति विद्महे एवमुक्त्वा महातेज जगाम सह दैवतैः त्रिविष्ठपम् ब्रह्मलोकम् लोकानाम् परमेश्वरः विश्वामित्रोऽपि तच्छ्रुत्वा ह्रिया किञ्चिदवाङ्मुखः दुःखेना महताविष्ठः समन्युर् इदम् अब्रवीत् तपश्च सुमहत्तप्तम् राजर्षिर इति माम विदुहु देवाः सर्षि सर्वे नास्ति मन्ये तपः फलम् एवं निश्चित्य मनसा भूय एव महातपाः तपश्चाचारधर्मात्मा काकुत्स्थ परमात्मवान् एतस्मिन् एव काले तु सत्यवादी जितेन्द्रियः